માતા લક્ષ્મીને પ્રસન્ન કરવા માટે તેમના બીજ મંત્રનો જાપ કરી માતા લક્ષ્મીને પ્રસન્ન કરીએ અને ઘરમાં ધનનું આગમન કરીએ. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે ધનપુરયે ધનપુરયે ચિંતાયે દુરયે સ્વાહા. ઓમ હ્રીમ શ્રીમ ક્લીમ ક્લીમ શ્રી લક્ષ્મી મમ ગૃહે
धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये
धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्ताये दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये
चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये
चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये स्वाहा। ॐ ह्रीं श्रीं क्लीं क्लीं श्री लक्ष्मी मम गृहे धनपूरये धनपूरये चिन्तायै दूरये दूरये